श्रीमद्भागवतमहापुराणं प्रथमस्कन्धः अथ एकादशोऽध्यायः. 11வது அத்தியாயம். துவாரகையில் கண்ணனுக்கு வரவேற்பு. சூத உவாச்ச ஆனர்த்தான் ச உபவ்ரஜ்ய ஸ்ருதாஞ்சனபதான் ஸ்வகான் தத்மௌ தரவரம் தேஷாம் விஷாதம் शमयन्निव स உச்சகாசே धवलोदरोदरोऽप्युरुक्रमस्याधरशो न शोणिमा दाध्मायमानः करकञ्जसम्पुटे यथाब्जषण्डे कलहंस उत्स्वनः तम् उपश्रित्य निनदं जगद्भयभयापहं प्रत्युध्ययुः प्रजाः सर्वा भर्तृदर्शनलालसाः तत्रोपनीतबलयोरवेर्दीपमिवादृताः आत्मा रामं पूर्णकामं निजलाभेन नित्यदा प्रीत्युत्फुल्लमुखाः प्रोचुः हर्षगद्गतया गिरा पितरं सर्वसुहृतम् अवितारमिवार्भकाः नतास्मते नाथ सदाङ्घ्रिपङ्कजं विरिञ्च वैरिञ्च्य सुरेन्द्रवन्दितं परायणं क्षेममिहेच्छतां परं न यत्र कालः प्रभवेत् परप्रभुः भवाय नस्त्वं भव विश्वभावन त्वमेव माताथ सुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाथा भवता स्म यद्वयं त्रैविष्टपानामपि दूरदर्शनं प्रेमस्मितस्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगं यर्ह्यम्बुजाक्षापससारभो भवान् कुरून्मधून्वाथ सुहृद्दिदृक्षया तत्राब्दकोटिप्रतिमहक्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युत इति चोदीरिता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या वितन्वन् प्राविशत्पुरीं मधुभोजदशार्हार्ह कुकुरान्धकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव सर्वतु सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैर्वृतपद्माकरश्रियं गोपुरद्वारमार्गेषु कृतकौतुकतोरणां चित्रध्वजपदाकाग्रैः अन्तःप्रतिहतातपाम् सम्मार्जितमहामार्गरथ्यापनकचत्वरां सिक्तां गन्धजलैरुप्तां फलपुष्पाक्षताङ्कुरैः द्वारि गृहाणां च दध्यक्षतफलेक्षुभिः अलङ्कृतां पूर्णकुम्भैः बलिभिर्धूपदीपकैः निशम्य प्रेष्ठमायान्तं वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्बो जाम्बवती सुतः प्रहर्षवे गोच्छशितशयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः सुसुमङ्गलैः शङ्खतूर्यनिनादेन ब्रह्मघोषेण चादृताः प्रत्युज्जग्मुरथैर्हृष्टाः। प्राणयागतसाध्वसाः। वारमुख्याश्च शतशो यानैस्तद्दर्शनोत्सुकाः। लसत्कुण्डलनिर्भातकपोलवदनश्रियः नटनर्तकगन्धर्वाः सूतमागतवन्दिनः। गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां। यथा विध्युपसङ्गम्य सर्वेषां मानमादधे। प्रह्वाभिवादनाश्लेषकरस्पर्शस्मितेक्षणैः आश्वास्य चाश्वपाखेभ्यो वरैश्चाभिमतैर्विभुः। स्वयं च गुरुभिर्विप्रैः सदारैस्थविरैरपि आशीभिर्युज्यमानोऽन्यैः वन्दिभिश्चाविशत्पुरं। राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्म्यान्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः। नित्यं निरीक्ष्यमाणानां यदभिद्वारकौकसां नैव तृप्यन्ति हि दृशः। श्रियो धामाङ्गमच्युतं श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां। बाहवो लोकपालानां सारङ्गानां पदाम्बुजं सितातपत्रव्यजनैरुपस्कृतः। प्रसूनवरर्षैरभिवर्षितः पतिः पिशङ्गवासा वनमालया भभौ। घनो यतार्गोढुबचापवैद्युतैः। प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्वमातृभिः। ववन्दे चिरसा सप्त देवकी प्रमुखा मुदा। ताः पुत्रमङ्गमारोप्य स्नेहस्नुदपयोधराः हर्षविह्वलितात्मानः शिशिचुर्नेत्रजैर्जलैः। अथाविशत्स्वभवनं सर्वकाममनुत्तमं प्रासादायत्र पत्नीनां सहस्राणि च 16। पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य सञ्जातमनोमहोत्सवाः। उत्तस्तुरारात्सहसासनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः। तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरे पतिं। निरुद्धमप्यास्रवदम्बुनेत्रयोः विलज्जतीनां भृगुवर्यवैक्लवात्। यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्घ्रियुगं नवं नवं। पदे पदे का विरमेत तत्पदाच्छलापि यच्छ्रीर्न जहाति कर्हिचित्। एवं नृपाणां क्षितिभारजन्मनाम् अक्षौहिणीभिः परिवृत्ततेजसां। विधाय वैरं श्वसनो यथानलं मिथो वदेनो परतो निरायुधः। स एष नरलोकेऽस्मिन्नवतीर्णस्वमायया। रेमे श्रीरत्नकूटस्थो भगवान् प्राकृतो यथा। उद्दामभावपिशुनामलवल्गुहासव्रीडावलोकनिहतो मदनोऽपि यासां। सम्मुह्य चापमहजात्प्रमदोत्तमास्ता यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः। तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम्। आत्मौपं येन मनुजं व्यापृण्वाणं यतो बुधः। एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्तैः यथा बुद्धिस्तदाश्रया। तं मे निरे बलामूढाः स्त्रैणं चानुव्रतं रहः अप्रमाणविदो बर्धुः ईश्वरं मतयो यथा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नैमिषियोपाख्याने श्रीकृष्णद्वारकाप्रवेशो नाम एकादशोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ॐ श्रीकृष्णार्पणमस्तु। हरिः ॐ श्रीगुरुभ्यो नमः।